प्रलम्बासुरवधम्। रामसग क्वाभिदिने कामद भगवन् गदो भवान् विपिनं सूनुभिरभिगोपानां धेनुभिरभि संवृतोल्लसद्वेषः सन्दर्शयन् बलाय स्वैरं वृन्दावनश्रियं विमलां काण्डीरैः सह बालैः भाण्डीरगमागमो वडं क्रीडन् तावत्तावगनिधन स्पृहयालुर्गोपमूर्तिरदयालुः दैत्य प्रलम्बनामा प्रलम्बबाहुं भवन्तमापेते जानन्नभ्यविजानन्निव तेन समं निबद्धसौहार्दः वटनिकटे पडुपशुपव्याबद्धं द्वन्द्वयुद्धमारब्धाः गोपान् विभज्य तन्वन् सङ्गं बलभद्रगं भवत्कमपि त्वद्बलभीरुं दैत्यं त्वद्बलगदमन्वमन्यथा भगवन् कल्पितविजेतृवहने समरे परयूदकं स्वदैधतरं श्रीदामानमदत्ताः पराजितो भक्तदासतां प्रदयन् एवं बहुषु विभूमन् बालेषु महत्सु वाह्यमानेषु रामविजितप्रलम्बो जहारतं दूरदो भवद्भीत्या त्वद्दूरं गमयन्तं तं दृष्ट्वा हलिनिविहितगरिमबले दैत्यस्वरूपमागात् यद्रूपात् स हि बलोऽभिचकितो बुहुदे उच्चतया दैत्यतनोः त्वन्मुखमालोक्य दूरतो रामः विगतभयो दृढमुष्ट्या वृषदुष्टं सपदि पिष्टवानेनं हत्वा दानववीरं प्राप्तं बलमालिलिङ्गितप्रेम्णा तावन्मिलतोर्युवयोः शिरसि हृदा पुष्पवृष्टिरमरगणैः आलम्बो भुवनानां प्रालम्बं निधनमेव मारचयन् कालं विहाय सद्यो लोलं भरुजे हरे हरे क्लेशान्। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।